हरि ओम्। नमस्कारः सर्वेभ्यः। एतस्य कार्यक्रमस्य सञ्चालनाय नीलाक्षी भगिनीं निवेदयामि। नीलाक्षी महोदय। हरि ओम्। ध्वनिः श्रूयते वा? आमाम्, आयाति। अस्तु। नमो नमः सर्वेभ्यः। अत्यंत हर्षस्य अयं यदद्य भाषा विभाग उत्तर प्रदेश द्वारा संचालित ऑनलाइन पाठ्यक्रम निर्माण योजना सितंबर मासे परतया शिक्षा दिवस आधृत्य अध्ययनीय संगोष्ठ्यां समुपस्थिताः सन्ति। समागतां अहं नीलाक्षी सिद्धेन ज्ञानाञ्जन शलाकया चक्षुरुन्मिलितं तस्मै श्रीगुरवे नमः। समागतेभ्यः शिक्षकेभ्यः एकवारं शिक्षक दिवसस्य हार्दिक्याः शुभकामनाः। समस्तेभ्यः शिक्षकेभ्यः शिक्षकेभ्यः शुभकामनाः। आकारयामि। कृपया महोदया सरस्वती वन्दनया कार्यक्रमं मङ्गलमय नीलम अस्ति वा? सर्वेभ्यः नमो नमः। हरिः ओम्। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय औषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् विष्णोरराटमसि विष्णोः स्वप्नेस्थो विष्णोः स्युरसि विष्णो ध्रुवोऽसि वैष्णवसिंहसि विष्णवे त्वाम् अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवे देवतेन्द्र विष्णवे वरुणो देवता ॐ द्यौः शान्तिः अन्तरिक्षं शान्तिः पृथिवी शान्तिः आपः शान्तिः औषधयः शान्तिः वनस्पतयः शान्तिः विश्वदेवाः शान्तिः
ब्रह्म शान्तिः सर्वं ग्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि शान्तिः सुशान्तिर्भवतु। मातुः सरस्वतीं स्तोतुं महोदयाय सादरं धन्यवादाः। अधुना वैष्णवी महाभागा संस्थानगीतिकां गास्यति। संस्थायाः गौरवं वर्धयित्वा सर्वेषां हृदयं स्पृशतु इति अहं भवतीं सस्नेहम् अनुरोधे। वैष्णवी शर्मा महोदय। नमस्कारः श्रोतेभ्यः। श्रुतिसार भार विचार भारं ग्राहयात्सखिफलमयं संस्कृतिं जनमोहि संवर्धयात् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरम् भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शयत् कवि संश्रितम संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकम् सारणधर्मलीनम् अलौकिकं बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योगप्रयोगपुरोहितादि सुराष्ट्रवैभवरक्षकम् नेत्रानिमीलितचक्षुषां द्रुतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्ति नवीनकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। धन्यवादः। मधुरकण्ठेन गीतिकां गीतवत्यै वैष्णवी महाभागे हार्दं धन्यवादाः। आतिथ्यं भारतीय संस्कृते महान् कश्चन संस्कारः अस्ति। अतिथिः देवो भव इति वाक्यस्माकं मार्गदर्शकम्। अधुना वयं समाकारयामः। प्रशिक्षकः श्रीमन्तं धीमन्तं दिवाकर त्रिपाठी महोदयं यश्च अस्मान् सर्वदैव स्वकं मार्गदर्शनं प्रदाय उपकरोति तं महोदयम् अहम् आमन्त्रयामि वाचिक स्वागतार्थं। दिवाकर त्रिपाठी महोदयम्। दिवाकर मणि त्रिपाठी महोदय।
ध्वनि श्रूयते वा? आं श्रूयते। दिवाकर मणि त्रिपाठी महोदय, भवतः स्वागतम् अस्ति वा? आम्। इदानीम् आगतः दिवाकर महोदयः। इदानीम् आगतः। ओम सृष्टौ या सर्गरूपा जगदपनविधौ पालिनी या च रौद्री संहारे चापि यस्या जगति या पराख्या पश्यन् तदनु भगवती वैखरी वर्णरूपा सा स्म विधि हरिगिरी साराधिता। उत्तर प्रदेश संस्कृत संस्थानम लखनऊ उत्तर प्रदेश शासनाधीना स्वायत्त शासित संस्था ऑनलाइन प्रशिक्षण अथ च पाठ्यक्रम निर्माण योजना अंतर्गत सितंबर मासीय सरल संस्कृत संभाषण शिक्षण दिवसम् आधृत्य एषा संगोष्ठी अधुना प्रवर्तमाना वर्तते। अस्यां गोष्ठ्यां समागताः अस्मत् प्रशिक्षण प्रमुखाः श्रीमन्तः श्री सुधिष्ठ महाभागाः एतेषां महोदयानाम् अहं हार्दं स्वागतम् अभिनन्दनं च व्याहरामि। पुनश्च संप्राप्त काले ये शिक्षकाः सन्ति, ये समन्वयकाः सन्ति, तेभ्यः समेभ्यः हार्दिक्यः शुभकामनाः। स्वागतस्य अग्रिमे क्रमे अस्मिन् मध्ये आभासिक रूपेण विराजमानाः प्रेरकाः अस्मत् संरक्षकाः मान्य निदेशक वर्याः श्री विनय श्रीवास्तव महोदय एतेषां महोदयानाम् अहं कार्यक्रमस्मिन् अभिनन्दनं विनय। भाषण योजनायाः पर्यवेक्षकं अथवा प्रभारी रूपेण यह कार्यं करोति तादृश योजना प्रभारिणं श्री भगवान सिंह महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। पुनश्च अत्र अस्मिन् कार्यक्रमे येपि शिक्षकाः प्रशिक्षकाः समन्वयकाः श्रीमन्तः धीरज मेथाणी वर्याः राधा शर्मा महोदयाः श्रीमन्तः दिव्यरंजन महाभागाः एतेषां समेषाम् अहम् अत्र अस्मिन् कार्यक्रमे हार्दिकं स्वागतम् अभिनन्दनं च करोमि। पुनः अत्र समुपस्थिताः सभासदगणाः अद्य वयम् ऑनलाइन माध्यमेन गूगल मीट पटले संस्कृत दिवसम् आचरामः। यथा भवन्तः जानन्ति यत् भारतस्य पूर्व राष्ट्रपतेः डॉक्टर सर्वपल्ली राधाकृष्णन महोदयस्य जन्मदिवसं
प्रतिवर्षं शिक्षक दिवस रूपेण आयोज्यते। अतः सितंबर मासस्य 5 दिनाङ्कः गुरूणां प्रति कृतज्ञतायाः दिवसो वर्तते। अयि मित्राणि, शिक्षकः केवलं पाठान् एव न पाठयति, मार्गम् अपि प्रदर्शयति। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः इति शास्त्रवचनं सर्वदा स्मरणीयम्। आचार्याः अस्माकं प्रेरणास्रोतांसि जीवनदीपाः संस्कारदातारः च भवन्ति। अतः अस्माभिः सर्वदा गुरूणां प्रति आदरः कृतज्ञता च धारणीया। विषयोपस्थापनक्रमे पत्रकारिता आधुनिक युगे अत्यन्तं प्रभावशालिनी विद्या अस्ति। सा पत्रकारिता समाजस्य चक्षुः कर्णौ वाणी च भवति। यत्र यत्र जनाः न गच्छन्ति तत्र तत्र पत्रकाराः स्वस्य लेखनशक्त्या च प्रबोधनशक्त्या च सर्वं विश्वं ज्ञापयन्ति। भाषा शिक्षण प्रशिक्षकः अपि तादृशः एव कर्ता भवति। यह छात्रान् शिक्षयति, यह भाषा माध्यमेन ज्ञानं वितरति। प्रशिक्षकोऽपि पत्रकारेण सदृशं समाजस्य निर्माणकर्ता भवति। यदि छात्रः संस्कृत भाषां पठति चेत् अस्य लेखनकला प्रचार प्रस्तुतिः संपादकीय शक्तिः च वर्धते। तदा तस्य व्यक्तित्वं च समृद्धं भवति। संस्कृत पत्रकारिता तु अस्माकं गौरवः। अनेन माध्यमेन संस्कृत भाषा न केवलं पाठशालायां ऑनलाइन पटले वा शिक्षते, अपितु जनजीवने समाजे अपि प्रवहति। मासिक पत्रिकाः च एतस्य उदाहरणानि सन्ति। केवलम् एतदेव अहं वदामि, पत्रकारिता समुत्कृष्ट समाजस्य दर्पणः, भाषा प्रशिक्षणं नूनं भवति पथप्रदर्शकम् इत्युक्त्वा अहं स्वकीयां वाणीं विरमामि। धन्यवादः। पुनः प्रणमामः। समागतानाम् अतिथीनां सुष्ठुतया स्वागतं विषयोस्थापनं च कृतवद्भ्यः दिवाकर मणि त्रिपाठी महोदयेभ्यः अहं कोटिशः धन्यवादम् अर्पयामि। प्रेरकः सूचकश्चैव बोधकस्तथा शिक्षको बोधकश्चैव शरेते गुरवः स्मृतः। कार्यक्रमस्य अग्रिमायां पङ्क्त्याम् अहम् उत्तरप्रदेश संस्कृत संस्थाने ऑनलाइन प्रशिक्षक रूपेण कार्यरतः श्रीमन्तम् अशोक मिश्र महाभागं या सर्वदा संस्कृत समुपासनायां निमग्नः संस्कृत मातु सेवकाः अस्मिन् कार्यक्रमे उपस्थिताः सन्ति। तां महोदयम् अहम् आकारयामि यत् महोदय भवान् स्ववाक्वचनैः वाक्शब्दैः अस्मभ्यम् अभिसंचिन्तयति। श्रीमन्तः अशोक मिश्र महाभागः। धन्यवादः भगिनी। सर्वेभ्यो शिक्षक दिवसस्य हार्दिक्याः शुभकामनाः। यथा निर्दिष्टम् अस्माभिः वार्तालेखनं कथं करणीयम्। सामान्यरूपेण वयं स्वकार्यक्रमस्य विवरणं समाचारपत्रेषु प्रेषयामः। तत्र ये प्रकाशकाः भवन्ति ते प्रथमदृष्ट्यामेव दृष्ट्वा अस्माकं समाचारपत्रं समाचारपत्रे प्रेषयन्ति। तदनुगुणं यदि वयं विलिख्य प्रेषयामः चेत् अस्माकं समाचारपत्रेषु आगच्छति। तस्य एकः निर्धारितः क्रमः वर्तते। तदेव क्रमम् अधुना अहं वक्तुं प्रयासं करोमि। अस्माकं कार्यक्रमस्य रूपरेखा आवली अस्माकं समीपे भवति एव। तदनुगुणं प्रारम्भे एव अस्माभिः सज्जा करणीया भवति। तस्य एकः विशिष्टः क्रमः। सर्वतोप्रथमं तस्य शीर्षकं कथं भवेत्। शीर्षकं
वक्तॄणां वचोभिः यद्वयं प्राप्तवन्तः ततः बहु संक्षिप्तरूपेण वयम् एकं शीर्षकं स्वीकुर्मः। तत् शीर्षकं संक्षिप्तं भवेत्, सारगर्भितं भवेत्, आकर्षकं च भवेत्। यदि तादृशम् अस्माकं शीर्षकं भवति तो तत्र झटिति एव ते स्वीकुर्वन्ति। तो अस्माकं वार्तालेखनस्य प्रथमः क्रमः अस्ति शीर्षकं संक्षिप्तम् आकर्षकं च भवेत्। द्वितीयं यस्य कार्यक्रमस्य वयं वार्तां लिखामः सः कार्यक्रमः केन आयोजितं, कदा आयोजितं, कस्मिन् पटले जातं, कुत्र अभवत्, कस्मिन् अवसरे आयोजितं। वार्तालेखनक्रमे द्वितीयः अस्ति तदेव। सर्वप्रथमं तस्य क्रमः लेखनीयः। कार्यक्रमः कस्मात् कारणात्, कस्मिन् समये, कुत्र च आयोजितं। तदनुगुणमेव तृतीयं सोपानं भवति। कार्यक्रमे मुख्यरूपेण प्रतिभागिनः किं किं प्रस्तुतवन्तः, तस्य क्रमः किम्। यथा अस्माकं कार्यक्रमेषु भवति सर्वप्रथमं गणेशवन्दनां भवति, सरस्वतीवन्दनां भवति, तदनन्तरं संस्थानगीतिका, अतिथिपरिचयं, प्रास्ताविकं, केन कृतं तदपि लेखनीयं। तद् लेखनसमये यः प्रस्तौति तस्य नाम पूर्वं लेखनीयं, कार्यक्रमः अन्ते। यथा अद्यतन कार्यक्रमे मंगलाचरणं भगिनी उक्तवती, नीलम भगिनी। तो नीलम भगिनी मंगलाचरणम् उक्तवती अथवा कृतवती, मंगलाचरणेन कार्यक्रमस्य प्रारम्भं कृतवती इति लेखनीयं। प्रथमे नाम अनन्तरं कार्यक्रमम्, एषः क्रमः भवति। अनन्तरं यदा अतिथेः आवाहनं भवति तदनन्तरं मुख्यातिथि महोदयस्य प्रमुखांशाः यत् विषयं स्वीकृत्य ते उक्तवन्तः ततः प्रमुखांशं वयं स्वीकृत्य तत्र योजयामः। मुख्यातिथि महोदयेन एवं एवं इति विषयं सम्पादितम्। तदनन्तरं पञ्चमः क्रमः भवति। मुख्यातिथि महोदयेन विशिष्टं किम् उक्तम्। एकवारं तु सामान्यरूपेण यद् विषयं स्वीकृत्य सः उद्बोधनं कृतवान् तद् लेखनीयं। तदनन्तरं विशिष्टं किमपि सः उक्तवान् अस्ति चेत् तस्य उल्लेखः करणीयः। अनन्तरं षष्ठमे क्रमे धन्यवादज्ञापनं कः कृतवान्, कथं कृतवान् इति, के जनाः उपस्थिताः आसन्, केषां प्रति आभारप्रकटनम् अभवत्। सर्वतो अन्ते कार्यक्रमे ये अन्ये उपस्थिताः आसन् तेषु ये प्रमुखाः भवन्ति तेषां नामानि वयं लिखामः। एतस्मिन् क्रमे इत्युक्ते अत्र 6 क्रमाङ्काः सन्ति। शीर्षकं, कार्यक्रमस्य अवसरः, क्रमः, अतिथेः मुख्यांशः, विशिष्टं, तदनन्तरं धन्यवादज्ञापनम्, अन्ते ये जनाः कार्यक्रमे उपस्थिताः आसन्। यदि वयं सर्वम् एतेन क्रमेण विलिख्य समाचारपत्रेषु दद्मः तो निश्चयेन ते ध्यानेन अवलोकनं कृत्वा तस्य सम्पादनं करिष्यन्ति। एषः एव क्रमः मम संज्ञाने आसीत्। एवमेव स्वविचारान् उक्त्वा अहं विरमामि। धन्यवादः। नमो नमः। संस्कृतस्य सेवनं संस्कृताय जीवनं लौकिकं समृद्धये भवतु तं समर्पणम्। भूरिशस्ते धन्यवादः महोदय। कार्यक्रमम् अग्रे अक्षारयित्वा अहं संस्कृतमातुः उपासकः, संस्कृत पठने पाठने योग्यः च उत्तरप्रदेश संस्कृत संस्थाने प्रशिक्षकरूपेण कार्यरतः श्रीमन्तः अंशुगुप्तमहोदयः अस्माकं मध्ये समुपस्थिताः सन्ति। अहं तान् महोदयं निवेदयामि यत् वार्ता कथं लेखनीया इत्यस्मिन् विषये स्वस्य विचारम् अस्माकं मध्ये उपस्थापयन्तु। श्रीमन् अंशुगुप्तमहोदय। धन्यवाद भगिनी।
अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। अत्र ये अपि उपस्थिताः सन्ति सर्वेपि गुरवाः। कारणम् अनुजाः भवन्तु, अग्रजाः भवन्तु, समकक्षिणाः भवन्तु च, सर्वैः वयं किमपि तो शिक्षामः एव। तो सर्वे गुरवाः, सर्वेभ्यो गुरु। तो अत्र उपस्थिताः अस्माकं मार्गदर्शकाः, प्रशिक्षण समन्वयकाः गिरिमठानी महोदयस्य अभिनन्दनं कुर्मः। पुनश्च संस्थानस्य ये अस्माकं मार्गदर्शकाः परामर्शकाः श्री भगवान् महोदयस्य अपि अहं तत्र अभिनन्दनं करोमि। अन्ये ये उपस्थिताः अस्माकं मित्राणि सर्वेषाम् अभिनन्दनं करोमि। यथा भवन्तः जानन्ति वार्ता अहं केवलं विमर्शं करोमि, प्रश्नचर्चां करोमि किञ्चित् कालनिमित्तमेव। अच्छा, भवन्तः यदि प्रथम स्तरस्य कक्षाम् आरम्भं कुर्वन्ति तदा प्रथमं बिन्दुः किं भवति? कश्चित् एकः वक्तुं शक्नोति वा? प्रथमबिन्दुः भवति मम नाम। परिचयः। बिन्दुः, हाँ, परिचयः। मम नाम इति तो बिन्दुः अन्ते यत्किमपि वैशिष्ट्यं वर्तते, परन्तु बिन्दुः भवति परिचयः। तथैव वार्तायाः अपि क्रमः भवति। यदि वयं पत्रकारितायाम् उपाधिं प्राप्नुमः, पत्रकारितायाम् उपाधिं कर्तुं गच्छामः, तदा तत्र पाठयन्ति जनः, तत्रापि परिचयः आवश्यकः। वार्तालेखनस्य परिचयः, वार्ता का 5W भवन्ति। 5W इत्युक्ते यथा वयं सप्तककाराः पठामः संस्कृतभाषायां, तथा अत्र वार्ता भाषायां भवन्ति पञ्चककाराः। किं भवन्ति? पञ्चककाराः। पञ्चककाराः के? पञ्चककाराः भवन्ति कदा, कुत्र, किं, कः, किमर्थं, कथम्। इत्युक्ते चिन्तयन्तु, अद्य एषः कार्यक्रमः प्रचलति, अस्य कार्यक्रमस्य वार्ता लेखनीया। अच्छा, अस्य कार्यक्रमस्य समयः कः, कदा इति प्रथमः बिन्दुः। कुत्र? आभासी कार्यक्रमः, सायंकाले 8 वादने आभासी कार्यक्रमं माध्यमेन क्या? संस्कृत वार्ता विमर्शः। कौन? उत्तर प्रदेश संस्कृत संस्थानेन। क्यों? शिक्षकाणां गतिः तीव्रा भवेत् इति विषयं तत्र अधिकृत्य कथं तो किमस्ति, एते पञ्चककाराः भवन्ति, ते मुख्य आधाराः भवन्ति वार्तालेखनस्य। प्रथमः यः पैराग्राफ् भवति, वयं हिन्दी भाषायां पैराग्राफ् इति वदामः, तद् भवति परिचयः। परिचयः अनन्तरं कार्यक्रमस्य आरम्भः, कथं जातं, केन कृतं, कः किम् उक्तवान्। तृतीयः क्रमः वैशिष्ट्यम्। अच्छा, एकम् इतोपि वदामि। पश्यतु, कश्चित् अतिथिः आगतः, सः स्वकीयं भाषणम् उक्तवान्। कदापि सर्वप्रथमं हेडिंग न लेखनीयम्। वार्ता लेखनस्य प्रथमः क्रमः, कदापि सर्वप्रथमं हेडिंग न लेखनीयम्। सर्वप्रथमं परिचयः लेखनीयः, कार्यक्रमस्य अंशः लेखनीयः। यथा अमुक कार्यक्रमस्य उद्घाटनं सरस्वती वन्दनया अनेन कृतम्। अत्र मुख्यातिथिः एषः आसीत्। मुख्यातिथिः स्वकीयोद्बोधने संस्कृत वैज्ञानिकी भाषा वर्तते इति विषयम् अधिकृत्य स्वकीयं प्रकाशं तत्र उत्पाटितवान्, तत्र उद्बोधनं दत्तवान्। अस्मिन् क्रमे अस्माकं विशिष्टातिथिः तत्र उपस्थितः आसीत्, सः तत्र उक्तवान्। इत्युक्ते कार्यक्रमस्य अंशः, कार्यक्रमस्य विवरणं, यः कार्यक्रमः सञ्जातः तस्य सम्पूर्णविवरणम् एकस्मिन् पैराग्राफ् मध्ये। तदनन्तरं किं भवति? वैशिष्ट्यम्। वैशिष्ट्यम् इत्युक्ते अतिथिना
यत् किमपि विशिष्टम् उक्तं तस्य सब हेडर दत्वा, इत्युक्ते चिन्तयन्तु शिवाकान्त द्विवेदी महाभागः अस्माकं कार्यक्रमे उपस्थितः। सः उक्तवान् संस्कृतेन विना आचरणस्य अलंकरणं न भवति। अच्छा, हमने क्या किया? वयं किं कृतवन्तः? एतत् साक्षात् चेपितवन्तः, तत्र संश्लेषितवन्तः। तथा न करणीयम्। आकर्षकं करणीयं चेत् क्रिया मध्ये स्थापनीया। अहम् उक्तवान्, अस्माकम् अतिथिः तत्र उक्तवान् यत् संस्कृतेन विना संस्कारस्य अलंकरणं न भवति। अब इसी को एतदेव आकर्षकं करणीयम्। अतिथि किम् उक्तवान्? संस्कृतेन विना न भवति संस्कारस्य अलंकरणम्। पश्यतु, क्रिया मध्ये आगतः। अनन्तरं तत्र एकं हाइफेन दत्वा द्विवेदी इति सब हेडर अभवत्। तस्य वैशिष्ट्यस्य यत् आसीत् तत्सर्वं तत्र स्थापितम्। अन्ते किम् उक्तं? कार्यक्रमे ये सहभागिनः, अस्माकं मित्राणि, अस्माकं जनाः, ये अपि तत्र उपस्थिताः। इत्युक्ते चतुर्षु तत्र पैराग्राफ् इत्यादिषु एव अस्माकं वार्ता समापनीया। अनन्तरं किं करणीयं? तेषु यत् पैराग्राफ् सन्ति तेषु एव अस्माकं चेतव्यः हेडिंग। एकं तु अभवत् संस्कृतेन विना संस्कारस्य न भवति अलङ्करणम्। इतोपि स्यात् उत्तर प्रदेश संस्कृत संस्थानेन सञ्चालितम् इमा योजना। संस्कृत संस्थानस्य कार्यक्रमः सम्पन्नः। इत्युक्ते क्रिया सर्वदा हेडर या हेडिंग भवति, तत्र मध्ये स्थापनीयं। तदा अस्माकं वार्तापि आकर्षिका भवति। यदा वार्ता आकर्षिका भवति तदा किं भवति? समाचारजनाः ये भवन्ति ते ततः एव साक्षात् स्वीकुर्वन्ति। विशिष्टतया ध्यानं दातव्यम्। अहं बहुत्र दृष्टवान्, संस्कृतेषु अपि हिंदी भाषासु अपि वर्तनीय शुद्धता। वयं संस्कृतस्य कार्यक्रमं कुर्मः, संस्कृतस्य आचरणं कुर्मः। तत्र किं भवति? समाचारपत्र वाहकाः ये भवन्ति, तत्र समाचारजनाः ये भवन्ति, तेपि विदुषाः एव खलु। ते चिन्तयन्ति अरे संस्कृत जनाः प्रेषितवान्, सम्यगेव स्यात्। तत्र यदि वर्तनीय शुद्धि भवति तदा ते किं वदन्ति? संस्कृत जनाः अशुद्धि वर्तनी कृतवान्, न स्वीकरोमि इति मनसा भवति तेषां। सः विषयः अपि एकः। तो अस्माकं किं करणीयं? मूलतः वार्तालेखन समये किं किम् अवधातव्यं? प्रथमं परिचयः। कस्य परिचयः? कार्यक्रमस्य। अत्र परिचये किं, कदा, कुत्र, कः कृतवान्, किं कृतवान्, कथं कृतवान्। एते पञ्चककाराः तत्र आगच्छेयुः। पञ्चककाराः आगच्छेयुः इत्युक्ते ककाराः न लेखनीयः, ककारस्य तत्र भावः लेखनीयः। तत्र परिचयः एकः विषयः। द्वितीयं कार्यक्रमस्य विवरणम्। तृतीयम् अतिथेः वैशिष्ट्यम्। चतुर्थं सहभागिनानाम् उपस्थितिः। चतुर्षु बिन्दुषु अपि यदि वयं कार्यं कुर्मः चेत् तत्र वार्तालेखने समस्या एव न आगच्छति। अन्ते ततः हेडिंग स्वीकरणीयम्। विषयः स्पष्टः खलु? कश्चित् प्रश्नः अस्ति या कर्तुम् इच्छति चेत् स्पष्टतया कर्तुं शक्नोति। नास्ति कश्चित् प्रश्नः वा? भ्राता, अन्ते हेडिंग कथं भवितुं शक्नोति? एकम् उदाहरणं दत्त्वा। भगिनी, अन्ते हेडिंग कथनस्य अभिप्रायः एषः नास्ति यत् हेडिंग अन्ते स्थापनीयम्।
हेडिंग उपरि एव स्थापनीयम्। कथनस्य अभिप्रायः तावत् केवलम् एतदेव, यदा वयं परिचयं लिखामः, विवरणं लिखामः, वैशिष्ट्यं लिखामः, कार्यक्रमस्य सहभागिनानाम् उपस्थितिः लिखामः चेत् वार्ता तत्र सम्पूर्णा भवति। तेषु 4 पैराग्राफ् इत्येषु एव अस्माभिः हेडिंग चेतव्यः। सा हेडिंग उपरि आनेतव्यः। स्पष्टम्? हेडिंग इत्युक्ते शीर्षकः। हाँ, शीर्षकः एव। शीर्षकः कदापि प्रथमं न लेखनीयम्। यदि प्रथमं शीर्षकं लिखति चेत् वार्ता कदापि उत्तमा न भवति। कारणं वार्ता लेखन समये बहु किमपि तत्र भवति, यतः वयम् उत्तमं शीर्षकं चेतुं शक्नुमः। यदि वयं पूर्वमेव तत्र शीर्षकं स्थापयामः तदा अस्माकं मनसि भवति शीर्षकं तु मया स्थापितमेव, तो उत्तम अंशाः तत्र त्यक्ताः भवति। स्पष्टम्? इत्युक्ते भवतः कथनस्य आशयः सः, यः शीर्षकः उपरि भवति तस्य चर्चा वयं मध्ये कुर्मः। न न न न, भवान् न अवगतवान्। अहं किं वदामि, यः शीर्षकः उपरि भवति तस्य वैशिष्ट्यं तत्र मध्ये सब हेडर दत्वा स्थापयितुं शक्नुमः। सब हेडर इत्युक्ते उपशीर्षक। स्पष्टम् एतावत्? अनन्तरं वयं वार्ता 4 पैराग्राफ् मध्येषु लिखामः, तेषु एव एकम् उत्तमं शीर्षकं चित्वा उपरि स्थापयामः। यदि पूर्वं स्थापयामः चेत् मध्ये उत्तमाः वार्ताः त्यक्ताः भवन्ति, तेषु वयम् उपरि पुनः स्थापयितुं न शक्नुमः। अस्माकं मनसि आगच्छति वयं शीर्षकं तु स्थापितवन्तः इति भावः आगच्छति, तदा पुनः न स्थापयामः। एतदर्थं वार्ता लेखनानन्तरमेव सदैव शीर्षकं स्थापनीयम्, उपरि एव स्थापनीयम्। एकं वार्तां न अवगतवती। लेखनानन्तरं कथं वयं शीर्षकस्य चयनं कुर्मः? यदा वयं तत्र पश्यतु, अहं किम् उक्तवान्, प्रथमं परिचयः, द्वितीयं कार्यक्रमस्य विवरणं, तृतीयं वैशिष्ट्यं, चतुर्थं कार्यक्रमे सहभागिनानाम् उपस्थितिः। तो अस्माकं पार्श्वे पैराग्राफ् द्वयम् अस्ति। तत्र प्रथमं पैराग्राफ् अस्ति कार्यक्रमस्य विवरणं, द्वितीयं पैराग्राफ् अस्ति वक्तुः वैशिष्ट्यं। तेषु एव एकम् उत्तमं, यदि कार्यक्रमस्य विवरणं, कार्यक्रमे सविता द्वारा कृतं सरस्वती वंदना इति शीर्षकं भवितुमर्हति। द्विवेदिना उक्तं यत् संस्कृतेन विना संस्कारस्य अलङ्करणं न भवति। किमस्ति, पैराग्राफ् द्वयं यद् मध्ये भवति तेषु तत्र उत्तमाः वार्ताः आगच्छन्ति, तत्र वयं श्रुत्वा लिखामः। यदि वयं पूर्वमेव शीर्षकं स्थापयामः तदा अस्माकं मनसि किम् आगच्छति यत् शीर्षकं तु स्थापितं, चिन्ता नास्ति, वयं साक्षात् लिखन्नेव भवामः, प्रसारयामः। किं करणीयं, यदि वयं सम्पूर्णवार्तां लिखामः, अनन्तरम् एकवारं वारद्वयं पठामः, तदा तेषु उत्तमा एकः अंशः चेतव्यः, तदेव शीर्षकं स्थापनीयम्। स्पष्टम्? एकवारं पुनः पश्यतु, भवती वार्तां लिखति, चिन्तयतु आज कार्यक्रम में फला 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 उपस्थित रहे। अब मुख्य अतिथि के उद्बोधन की सारी बातें आपने कहाँ लिखी? मुख्य अतिथि के उद्बोधन की सारी बातें आपने पैराग्राफ में लिखी। तो पैराग्राफ लिखने के बाद यदि आप उनकी बातों में से शीर्षक को चुनेंगे तो वो उत्तम शीर्षक आप चुन सकेंगे। यदि आप पहले ही भाषण जब दे रहे हैं उसी में से आपने एक शीर्षक को चुनकर ऊपर लिख दिया तो हमारे मन में एक भाव आ जाता है कि हमने शीर्षक लिख लिया। तो हम सीधे क्रम में सीधे उनका कार्यक्रम विवरण लिखते हैं, भाषण लिखते हैं, विशिष्टता लिखते हैं और खबर को प्रसारित कर देते हैं। उससे खबर की वैशिष्टता भंग हो जाती है। 5W का क्रम आरंभ करते हुए आप खबर का विवरण दीजिए, फिर खबर की विशिष्टता को लिखिए, मतलब कार्यक्रम का विवरण दीजिए, कार्यक्रम की विशिष्टता को लिखिए, तत्पश्चात कार्यक्रम में सहभागी की उपस्थिति लिखिए,
4 पैराग्राफ में खबर समाप्त। और जब चारों पैराग्राफ आप लिखेंगे, उसको 2 बार पढ़ेंगे, तो आपको स्वयं में एक अनुभव आएगा कि हमने क्या लिखा है, इसमें से अच्छा क्या हो सकता है, उसको फिर शीर्षक बनाइए। अभी स्पष्ट हुआ? इदानीं स्पष्टं। भवतः कथनस्य आशयः मुख्य अतिथि महोदयस्य यद् उद्बोधनं सम्पूर्णं भवति तद् सम्पूर्णं श्रुत्वा एव शीर्षकस्य चयनम्। हाँ, वयं किं कुर्मः मुख्यमन्त्री महोदयस्य उद्बोधनं वयं किं कुर्मः, मुख्यमन्त्री महोदयस्य उद्बोधनं चलति, सः किमपि विशिष्टम् उक्तवान्, वयं साक्षात् तत्र हेडिङ्ग् मध्ये स्थापयामः। अरे एतद् उक्तवान्, झटिति स्थापयामः अथवा न, अहं सम्यक् वदामि उत न, एतत् कुर्मः अथवा न, सम्यक् एतदेव कुर्मः। अनन्तरं मुख्यतिथि यदा मम हेडिङ्ग् जातं, मम शीर्षकं जातम्, अनन्तरं मुख्यतिथिः उत्तमं किम् उक्तवान्, किं वयं तदपि तु स्थापयितुं शक्नुमः वा? अस्तु, वार्तां कः लिखति? पश्यतु, एकस्य दायित्वं भवति चेत् एकः लिखति अथवा सर्वे लिखन्ति? भाषणं सर्वेपि लेखयितुं शक्नोति। समूहः भवति, कार्यक्रमे सदैव एकता स्थापनीया। एकस्य दायित्वं दत्तं, सः एव सर्वं सः एव लिखेत् इति वरं, परन्तु अस्माकमपि तत्र सहयोगः भवेत् इति अस्माकं दायित्वं। किमस्ति, सः वार्तां लिखितवान्, समूहे पातितवान्, तदा श्वेता भगिनी किम् उक्तवती, अरे मुख्यतिथि एतदपि उक्तवान्, एषा शीर्षकः उत्तमः भवितुं शक्नोति। तो किं कृतवती श्वेता भगिनी, तत्र वार्तायाः एडिटिंग कृतवती, शीर्षकम् अन्यत् स्थापितवती, तदा पुनः तत्र समूहे स्थापितवती। तदा ओम दत्त द्विवेदी महोदय तस्मिन् समूहे आसीत्, सः श्रुतवान्, अच्छा एतदपि शीर्षकं भवितुं शक्नोति। तदा किं भवति, शीर्षकम् एकम् एव न भवति, 4-5 शीर्षकं दत्त्वा, दिनाङ्कं दत्त्वा, 4 पैराग्राफ् मध्ये वार्तां दत्त्वा, यदि वयं समाचारपत्राणां कृते प्रेषयामः, तेषु उत्तमं शीर्षकं यदि ते चयनं कुर्वन्ति तदैव स्थापयन्ति। एकमेव शीर्षकं दद्मः इति एव विषयः नास्ति, 4 शीर्षकाः अपि दातुं शक्नुमः। किमस्ति, एकः एव शीर्षकः दातव्यः इति विषयः नास्ति। अहं बहुषु समूहेषु अभवन्, जनाः मम वार्तालेखन विषयमपि ज्ञातवन्तः स्युः। अहं सर्वदा 3 अथवा 4 शीर्षकाः एव लिखामि। मया सह ये बौद्धिकसत्रेषु आसन् ते जानन्ति स्युः। तदा किं भवति, ते पत्रकाराः जनाः भवन्ति, तेषां कृतेपि क्लेशः न भवति। अरे एतदागतम्, एतदेव प्रसारयतु। स्पष्टम्? अधुना स्पष्टमेव। किमस्ति, सर्वदा ध्यातव्यः, अस्माकं प्रेरणासत्रं भवति। अस्माकं मनसि किं भवति, एतत् दायित्वम् एतस्मै दत्तं, सः एव कुर्यात्, स्वाहा भवेत् अथवा कार्यक्रमः भवेत्। भवतु नाम, सः करिष्यति एव, तस्मै करणीयमेव, सः करिष्यति एव, तेन करणीयमेव। परन्तु यदि तस्याः समस्याः तस्य समस्याः काचित् आगता, अस्माकं किं दायित्वं? समस्याः न आगता स्यादपि समूहः तथा भवेत्, सर्वविधवार्ता सर्वविधगतिविधयः समूहे एव भवेयुः। समूहस्य प्रत्येकः व्यक्तिः, प्रत्येकः जनः तत्र सक्रियः भवेयुः। तदा एव उत्तमः कार्यक्रमः भवति, उत्तमाः वार्ताः गच्छन्ति, उत्तमाः अतिथिः आगच्छति, उत्तमतया कार्यक्रमस्य सम्पादनं शक्यते। स्पष्टता अस्ति? अन्यत् यद्यपि प्रश्नाः स्युः चेत् प्रष्टुं शक्नुवन्ति, अन्यथा अहं तत्र आज्ञामिच्छामि। एतावदेव मम विषयः आसीत्, विमर्शस्य विषयः आसीत्। यथा अस्माकं तत्र प्रशिक्षण समन्वयक महोदयेन आदिष्टं यत् भवतः विमर्शः करणीयः, विमर्शस्य विषयः अस्ति। विमर्शे भवन्तः प्रश्नमपि कर्तुं शक्नुवन्ति,
अहम् उत्तरमपि दातुं शक्नोमि तथा विषयः समाप्तः। अधुना अहम् आज्ञाम् इच्छामि। प्रश्नाः स्युः चेत् प्रष्टुं शक्नुवन्ति। नमस्ते, धन्यवादः। वार्ता कथं लेखनीया इत्यस्मिन् विषये समस्तसन्देहनिर्वर्तकेभ्यः अंशुगुप्तमहोदयेभ्यः हार्दं धन्यवादाः। महोदयाय एकं निवेदनमपि अस्ति यत् महोदय अद्यतनीयाः गोष्ठ्याः वार्ता लेखयित्वा कृपया समुपलब्धं कारयन्तु। धन्यवादः। पुनः एकवारं कृपया उद्बोधयतु। महोदयः एकं निवेदनमस्ति यत् अद्यतनीयाः गोष्ठ्याः वार्ता अपि लेखयित्वा कृपया अवश्यमेव अहं वार्तां विलिख्य समूहे अपि स्थापयामि, प्रशिक्षक समन्वयक महोदयाय अपि प्रेषयामि। अच्छा, एकः विषयः इतोपि समाचारपत्रेषु कदापि 7:00 समाचारः न प्रेषणीयः, तदा तत्र प्रकाशनं न भवति। यदि अस्माकं कार्यक्रमः 7:00 अस्ति चेत् अग्रिम दिवसे मध्याह्नकाले प्रेषणीयः। प्रातः यदि प्रेषयामः तदापि वार्ता मृता भवति। मध्याह्नकाले प्रेषयामः चेत् ते बाक्स् मध्ये अपि स्थापयन्ति, तेषां व्यवहारः तथा भवति। अद्यतनीया वार्ता अहं यथा आदेशः अस्ति सञ्चालक महोदयायाः, अहम् अद्यतनीया वार्तां विलिख्य समूहे अपि स्थापयामि, प्रशिक्षक समन्वयक महोदयाय अपि प्रेषयामि। पुनः भवन्तः तत्र द्रष्टुं शक्नुवन्ति इति। धन्यवादः। अस्तु, धन्यवाद महोदय। जानाति विविधाः भाषाः, जानाति विविधाः कलाः, आत्मानं सा न जानाति यो न जानाति संस्कृतम्। अधुना अस्मिन् कार्यक्रमे शोभन्ते प्रतिफलम् अस्माकं मार्गदर्शनं कुर्वाणः। योजना प्रबन्धने सदैव तस्याः गृहे गृहे संस्कृतं योजनायाः योजना समन्वयक रूपेण कार्यरतः श्रीमन्तम् अनिल गौतम महाभागाः अद्यतनस्य कार्यक्रमरूपेण महोदयं निवेदयामि यत् महोदय भवान् प्रस्तुतयन्तु, प्रेरयन्तु च। श्रीमन् गौतम महोदय। हरि ओम। ध्वनि आयाति? ओम श्रूयते। ओम महोदय, ओम आयाति। वंदे संस्कृत मातरम। प्रथमो ज्ञानस्य देवी सरस्वतीं नमस्कृत्य महान दार्शनिकः शिक्षाविदः स्वतंत्र भारतस्य प्रथम उपराष्ट्रपतिः अथ च द्वितीयो राष्ट्रपति रूपेण पदम् अलंकृतवन्तः श्रीमन्तः डॉक्टर सर्वपल्ली राधाकृष्णन महोदयानाम् अवतरणावसरे शिक्षक दिवसस्य सर्वाभ्यश्च हार्दिक्यः शुभकामनाः। सत्रेऽस्मिन् विराजमानाः सन्ति अस्माकं प्रशिक्षण प्रमुखाः वैयाकरणाचार्याः विज्ञ विचक्षणाः श्रीमन्तः धीरज मैठाणी महाभागाः ऑनलाइन समन्वयक रूपेण कार्यं कुर्वन्तः श्रीमन्तः दिव्यरंजन महाभागाः ऑनलाइन समन्वयिका रूपेण कार्यं कुर्वती सुश्री राधा शर्मा महोदयाः कार्यक्रमस्य अस्य संचालिका रूपेण कार्यं कुर्वती नीलाक्षी श्रीवास्तव महाभागाः अथ च सर्वे ऑनलाइन गृहे गृहे संस्कृतं योजनायाः प्रशिक्षकाः
सर्वेभ्यः स्वपक्षतः अथ च संस्थान पक्षतः स्वागतं वंदनम् अभिनंदनं च व्याहरामि। अयि मान्याः, अद्य शिक्षक दिवसः वर्तते। वस्तुतः अद्य डॉक्टर राधाकृष्णन महोदयानां जन्मदिवसः अपि अस्ति। सितंबर मासस्य पंचदिनाङ्के 1888 तमे वर्षे मद्रास राज्यस्य चित्तूर जनपदस्य तिरुवन्तनी इत्यस्मिन् ग्रामे महोदयानाम् अवतरणम् अभवत्। सः ग्रामः अधुना तमिलनाडु प्रदेशस्य तिरुवल्लूर जनपदे अवस्थितः अस्ति। 1939 तमे वर्षे महोदयः काशी हिंदू विश्वविद्यालयस्य कुलपतिः इति पदम् अलङ्कृतवान्। तस्मिन् एव समये महोदयानां जन्मदिवसः आसीत्। महोदयानां जन्मदिवसम् आचरयितुं तेषां मित्राणि तस्य गृहं गतवन्तः। ते जनाः उक्तवन्तः, महोदय, वयं सर्वे किमपि उपायनं न नीतवन्तः। भवान् वदतु किम् उपायनम् इदानीम् इच्छति। महोदयेन उक्तं यत् किमपि उपायनं मम अभिलाषा नास्ति। मह्यम् एकम् एव उपायनं यच्छन्तु यत् मम जन्मदिवसं शिक्षक दिवस रूपेण आभारते आचरन्तु। येन प्रतिवर्षं छात्राः शिक्षकाः अस्मत्परतया प्रेरणां प्राप्नुयुः। तस्मात् दिवसात् आरभ्य अद्य पर्यन्तं शिक्षक दिवस इति समारोहः सर्वत्र समाचरन्ते। तस्मिन् एव क्रमे आभासिक पटले वयम् अत्र एकत्रिताः सन्ति। विषयः आसीत् संस्कृत भाषायां वार्ता लेखनं कथं भवति इति। तत्र ऑनलाइन प्रशिक्षकाः श्रीमन्तः अशोक मिश्र महाभागाः स्वस्य उद्बोधने उक्तं यत् किञ्चित् क्रमिक रूपेण वयं यदि वार्तां लिखामः चेत् समाचारपत्रेषु प्रसारयितुं समर्थाः भवामः। तेन महोदयेन क्रमः इति क्रमस्य इति उद्बोधनम् अपि कृतवन्तः। यथा प्रप्रथमं शीर्षकः, पुनः कार्यक्रमस्य आयोजकः कः, कुत्र आयोजितं, तस्य मुख्य विषयः कः इति महोदयेन उक्तम्। ततः परम् ऑनलाइन प्रशिक्षक महोदया श्रीमन्तः अंशु गुप्ता महाभागाः स्वस्य उद्बोधने पंचककारं स्वीकृत्य वार्तालेखनस्य व्याख्यां कृतवन्तः। भवन्तः सर्वे प्रश्नम् अपि कृतवन्तः। अहम् आशासे यत् महोदयानाम् उद्बोधनस्य किञ्चित् प्रभावः अस्माकम् उपरि भविष्यति एव। अतः तदनुगुणं वयं कार्यं करिष्यामः इति आशासे।
इदानीं पुनः सर्वेभ्यो धन्यवादं विज्ञाप्य स्वकीयं वाणीं विरमामि। जयतु भारतं, जयतु संस्कृतम्। भवद्भ्यः प्रणिपातं विधाय धन्यताः आश्रियते। भवदीयं मार्गदर्शनं पाथेयरूपेण वयं स्वीकुर्मः। पुरुषस्ते धन्यवादः महोदय। अतिथिवृन्दः अस्माकं कार्यक्रमस्य शोभां वर्धयन्ति। अतः एकस्मात्रम् अस्मिन् किञ्चित् समस्या आगता। क्षम्यताम्। साम्प्रतं सः कालः समागतः यस्य अस्माभिः प्रतीक्षा सर्वैरपि क्रियन्ते। अस्माकं संस्थानस्य नेतृत्वकर्तारः प्रतिक्षणम् अस्मभ्यं प्रेरणाप्रदातारः समग्रे उत्तरप्रदेशे संस्कृतध्वजस्य उत्तोलकाः अस्य भाषाविभागीये उत्तरप्रदेशशासनाधीनस्य उत्तरप्रदेशसंस्कृतसंस्थानस्य प्रशिक्षणसमन्वयक इति पदम् अलङ्कुर्वाणः श्रीमन्तः दिव्यरञ्जन महाभागाः अस्माकं मध्ये विराजन्ते। अहं तान् महोदयान् प्रार्थयामि, निवेदयामि यत् महोदय कृपया भवान् अत्र आगत्य अस्मान् सर्वान् स्ववाक्वचनैः वाक्सङ्गणैः अभिसङ्ख्ययन्तु। श्रीमन् दिव्यरञ्जन महोदयः। ओम समिद्दिवसे वृषन्नग्ने विश्वानिर्य इडस्पदे समिध्यसे सनो वसुन्याभर। ओम शांति शांति शांति। सर्वादुहं सर्वेभ्यः सम्माननीय प्रशिक्षकेभ्यः शिक्षक दिवसस्य शुभकामनाः प्रयच्छामि। अस्मिन् शुभावसरे अत्र एतत् सत्रं समायोजितं। तत्र यः मुख्य विषयः आसीत् वार्तालेखनप्रकारः, तं विषयम् अवलम्ब्य अस्माकं प्रशिक्षकौ स्वविचारान् प्रकटितवन्तौ। आशासे भवन्तः समेपि तं विषयम् अवगतवन्तः इति अहं मन्ये। पुनश्च अद्यतनसत्रस्य मुख्य अतिथिपदं ये अलङ्कुर्वन्ति डॉक्टर अनिल गौतम वर्याः अपि स्वविचारान् प्रकटितवन्तः। कदारभ्य अस्य दिवसस्य समाचरणम् आरब्धं, कथं च आरब्धं, मुख्यतया एतं विषयम् अत्र अस्मत्पुरतः प्रस्तुतवन्तः। प्रायः भवन्तः समेपि जानन्ति, शृण्वन्ति, एतं दिवसम् आचरन्ति। भवन्तः समेपि प्रशिक्षकाः, गुरवः, आचार्याः। कदाचित् मनसि प्रश्नाः अपि समायान्ति, कदाचित् समाधानमपि अस्माकं मनसि अस्ति, उत्तराणि अपि सन्ति। पुनरपि किञ्चित् सामान्यतया एकः प्रश्नः यत् मनसि उदेति कि शिक्षकः कः, साधु शिक्षकः कः, गुरु कः, आचार्य कः। तत्र श्लोकः अस्ति, श्लिष्टा क्रिया कस्यचित् आत्मसंस्था संक्रांतिरन्यस्य विशेषयुक्ता यस्योभयं ससाधु शिक्षकाणां धूरी प्रतिष्ठापयितव्य एव। अर्थात केचन तादृशाः सन्ति येषां पार्श्वे ज्ञानं तु अस्ति, परं
ते अन्यान् शिक्षयितुम् अन्यान् बोधयितुं न शक्नुवन्ति, न पारयन्ति। पुनश्च केचन तादृशाः सन्ति अन्यान् तु उपदिशन्ति परं स्वयं तानि कर्माणि न कुर्वन्ति। परं एकः शिक्षकः उच्चस्तरे कः अस्ति, यः धूरी तत्र संस्थापितः भवति, यस्य पार्श्वे वा येषां पार्श्वे उभयथा शक्ति वर्तते, ज्ञानमपि अस्ति, आचरणमपि कुर्वन्ति, अन्यान् च बोधयितुमपि शक्नुवन्ति, उपदेष्टुं शक्नुवन्ति। ते एव गुरवः, ते एव शिक्षकाः। अतः अस्मत्सु एतादृशाः गुणाः स्युः कि वयं पठितवन्तः चेत् ज्ञानं तु प्राप्तवन्तः, परम् अन्येभ्यः ज्ञानं दातुम् अपि वयं समेपि समर्थाः भवेम इति मनसि निधाय अस्माकं सर्वदा परिश्रमः अस्माकं लक्ष्यं भवेत्। तत्र शंकराचार्य प्रश्नोत्तरी एकं पुस्तकम् अस्ति, तत्र अस्ति को वा गुरु, अयं प्रश्नः उदेति। तत्रापि आगच्छति न यो हि हितोपदेष्टा, यः हितम् उपदिशति स एव गुरुः। तथैव वयं मुख्यतया संस्कृतं पठामः, संस्कृतमेव पाठयामः, वेदस्य उपदेशं कुर्मः, गीतायाः उपदेशं कुर्मः, स्मत्शास्त्राणाम् उपदेशं कुर्मः। तदनुगुणं पश्यामश्चेत् तत्र ऋग्वेदे मन्त्रः अस्ति, अर्धऋचैरुक्थानां रूपं पदैराप्नोति निविदः, प्रणवै शस्त्राणां रूपं पयसा सोम आप्यते। अर्थात यह वैदिक मंत्रानपि पृथक पृथक तत्र पदच्छेदं कृत्वा एकम एकम अंशं स्वयं अवगम्य अन्यान् बोधयितुं शक्नोति, स एव गुरुः अस्ति। परं सम्प्रति कदाचित् तस्मिन् समाजे न तु सर्वेपि, परं केचन तु तादृशाः दृश्यन्ते एव, येषां लक्ष्यं पदं तु अस्ति, शिक्षकः पदम् अलं कुर्वन्ति शिक्षकत्वेन, परं लक्ष्यं किमस्ति, केवलं पणकमेव, रूप्यकमेव। तादृशानां कृते उक्तमस्ति कि लब्धास्पदोऽस्मीति विवादभीरो स्थितिक्षमाणस्य परेण निन्दां यस्यागमः केवल जीविकायै तं ज्ञानपण्यं वणिजं वदन्ति। तादृशाः ये सन्ति ते न तु गुरवः अपितु तादृशाः ये सन्ति ते किं वणिजाः एव सन्ति। कि पदं वयं प्राप्तवन्तः, अहं पदं प्राप्तवान्, तत्र कस्मिन्नपि विवादे पतितुं न इच्छामि, कि कश्चित् निन्दां करोति तदा अपि कश्चन तत्र किमपि उत्तरं न ददामि। केवलं मम लक्ष्यम् आसीत् पदं प्राप्तुं, पदम् अहं प्राप्तवान्, रूप्यकम् अर्जयामि, जीविका मम चलति, अतः मम केनचित् सह सम्बन्धः एव नास्ति। एतादृशः एव भवति सः गुरुना, सः कः वणिजः एव भवति। अतः अस्माकम् आचरणं तादृशं न भवेत्। सम्प्रति एतत् सर्वम् आवश्यकं, परं पदं प्राप्य अपि वयं तत्र सर्वेभ्यः उत्तराणि दातुं सर्वदैव सक्षमाः भवेमः। पुनः यदि शिष्यः अस्ति, यदि गुरोः तत्र लक्षणानि सन्ति, गुरुः कीदृशः स्यात्, तो शिष्योऽपि कीदृशः स्यात्, कथं ज्ञानं प्राप्नुयात्, तत्र भगवद्गीतायां लिखितं वर्तते, तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। अर्थात सर्वदा विनम्रतया समर्पणेन श्रद्धया गुरोः सन्निकटं
आगत्य यह प्रश्नं पृच्छेत् सेवां कुर्यात् सः एव उत्तरं प्राप्तुं शक्नोति, सः एव तत्त्वं ज्ञातुं शक्नोति। अतः शिष्येण अपि सर्वदा श्रद्धया गुरोः शुश्रूषा करणीया एव। तत्र तु उक्तमपि एकाक्षर प्रदातारं यो गुरुं नाभिवन्दते श्वान यो निष्तं गत्वा चाण्डाल श्वभिजायते। तो तत्र गणना तु तादृशा अस्ति। अस्माकं गुरुभ्यः संज्ञा पितृसंज्ञा अपि प्रदीयते। जनिता चोपनेता च यस्तु विद्यां प्रयच्छति जन्मदाता भयत्राता पंचेते पितरस्मृता। तो पितृषु अस्माकं पितरः ये भवन्ति तद्वत् स्थानं गुरुणां कल्पितं वर्तते। अतः शिष्याणामपि कर्तव्यं गुरोः सम्मानं ते कुर्युः, श्रद्धया गुरोः आदेशस्य पालनं कुर्युः। अथ च गुरून् प्रति सर्वदैव कृतज्ञता भवेत्। यदि कश्चित् वदति गुरुदक्षिणां दास्यामः, गुरुदक्षिणां किं वा दातुं शक्नोति कश्चित्, परं तस्य श्रद्धा समर्पणम् एव गुरुदक्षिणा वर्तते। तत्र आर्यभाषायां दोहा अस्ति, यह तन विष की वेलरी गुरु अमृत की खान, शीश दियो जो गुरु मिले तो भी सस्ता जान। तो अतः सर्वदा अस्माकं कृतज्ञता गुरून् प्रति भवेदेव। अथ च ये गुरवः सन्ति प्रशिक्षक पदम् अलङ्कुर्वन्ति, तेषामपि कर्तव्यम् अस्ति कि तेपि तादृशाः स्युः, तेषाम् आचरणमपि तादृशं स्वशिक्षक अस्माभिः सर्वैः एव अवधातव्यं स्यात्। नाधिकं वच्मि, एतावदेव उक्त्वा पुनरेकवारं सर्वेभ्यः शिक्षकदिवसस्य शुभकामनाः प्रयच्छन् स्वां गिरां विरमामि। धन्यवादः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। अतीव वैदुष्यपूर्णम् उद्बोधनं भवदीयम् अकर्ण्य वयं सर्वे भवद्भिः स्नातिताः। भवद्भ्यः प्रणिपातं विधाय धन्यतां निवेदये। अग्रे अपि समये समये लब्धे अवश्यं समागम्यताम् आशीर्वादं प्रदातुम् इति अनुरुन्धे। अधुना धन्यवाद ज्ञापनस्य समयः आगतः। यतोहि अतिथीनां स्वागतं यथावत् कृतम्, अधुना समापन समये सर्वेषां कृते कृतज्ञता वक्तव्या। अतः धन्यवाद ज्ञापनं करिष्यन्ति सचिन शर्मा महोदयः। एषः महोदयः गृहे गृहे संस्कृतम् इति योजनायाः ऑनलाइन प्रशिक्षक इति पदं समलङ्कुर्वन्ति। महोदयं सादरं निवेदये धन्यवाद ज्ञापयितुं। सचिन शर्मा महोदयः। धन्यवादः महोदय। अखण्डमण्डलाकारं व्याप्तं येन चराचरं यत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। नमो नमः। सुसन्ध्या। आदौ अस्यां सभायाम् आभाषिकरूपेण समुपस्थितान् ज्येष्ठान् प्रशिक्षकान्, सभायाः कारणभूतान् प्रशिक्षु जनान् च प्रणम्य अहं धन्यवाद आभार ज्ञापनं च करोमि। मदीयम् अत्यन्तं सौभाग्यं यत् आभारं वक्तुं सञ्चालिकया नीलाक्षी महोदया अहम् आदिष्टवती। भाषा विभागः उत्तर प्रदेश शासनाधीना स्वायत्तशासी संस्था उत्तर प्रदेश संस्कृत संस्थानं लखनऊ द्वारा संचालितं
ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण इति योजनान्तर्गतं सितंबर मासे सरल संस्कृत भाषा शिक्षण कक्षाणां स्पर्धया शिक्षक दिवसम् आधृत्य एषा प्रशिक्षक संगोष्ठी संस्थानेन आयोज्यते। अद्य शिक्षक दिवसः वर्तते, अतः भवतां सर्वेषां शिक्षकेभ्यः शिक्षक दिवसस्य हार्दिक्याः शुभकामनाः। आदौ अस्याः सभायाः गौरववर्धकेभ्यः अस्माकं मार्गदर्शनं कृतवद्भ्यः आदरणीयेभ्यः उत्तर प्रदेश संस्कृत संस्थानस्य प्रशिक्षण प्रमुखेभ्यः मथुरायां स्थिते संस्कृति विश्वविद्यालयस्य आयुर्वेदिक मेडिकल महाविद्यालयस्य आचार्येभ्यः श्रीमती सुधीश कुमार मिश्र वर्येभ्यः अहं धन्यवादान् आभारं च वितनोमि। अस्माकं सौभाग्यम् अस्ति यत् महोदयः स्वस्य समयम् अस्माकं कृते दत्तवन्तः। उत्तर प्रदेश संस्कृत संस्थानस्य प्रधान सहायकः अस्याः योजनायाः योजना प्रभारी श्रीमान भगवान सिंह चौहान महोदयाय अपि हार्दिकः धन्यवादः। तथा च अस्मभ्यं सर्वदैव सततं निरन्तरं येषां संयोजनं मार्गदर्शनं च लभ्यते तादृशाः योग्याः कुशलाः च समन्वयकाः श्रीमान धीरज मेघानी वर्यः, दिव्य रंजन वर्यः, राधा शर्मा महोदया, अनिल गौतम वर्यः च अत्र उपस्थिताः सन्ति। महोदयेभ्यो अपि अहं धन्यवादम् आभारं च वच्मि। कार्यक्रमेऽस्मिन् ये जनाः स्वस्य प्रतिभां प्रदर्शितवन्तः यथा मनसञ्चालनं कृतवती नीलाक्षी श्रीवास्तव महोदया, मंगलाशरणं कृतवती महोदया, नीलम रानी महोदया, संस्थान गीतिका वैष्णवी शर्मा महोदया, विशेष उपस्थापनम दिवाकर मणि त्रिपाठी महोदयः, कथम लेखनीया वार्ता समाचार पत्रेषु अशोक मिश्र महोदयः, तकनीकी सहयोगिनौ गोपाल मिश्र महोदयः, महेंद्र मिश्र महोदयः च भाषा शिक्षण प्रशिक्षकः पत्रकारितायाः विषये च यः उक्तवान् अंशु गुप्ता महोदयः। एतेषां सर्वेषां कृते अपि अहं धन्यवादं वितनोमि। पुनश्च आसत्रं यावत् धैर्यपूर्वकं संस्कृत ज्ञान विवाह सभः प्रशिक्षु बान्धवाः समुपस्थिताः सन्ति, तेभ्यः सर्वेभ्यः अहं धन्यवादान् ददामि, करोमि, वितरोमि च। नमो नमः। वदतु संस्कृतं, जानातु भारतं। संस्कृतेन चिन्तनं, संस्कृतेन भाषणं, संस्कृतेन पाठनं, संस्कृताय जीवनम्। धन्यवादः सर्वेभ्यः। धन्यवादं ज्ञापितवते महोदयाय अपि सादरम् अभिवन्द्य धन्यतां निवेदये। सत्रावसाने शान्तिमन्त्रेण सम्पूर्तिः स्यात् इति पूनम सिंह महोदयां निवेदये। कृपया शान्तिमन्त्रं करोतु। पूनम सिंह महोदय। सर्वेभ्यः नमो नमः। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिर कल्याणी, सत्यशील शांत समीरा ज्ञान जगा कटिता चले चले कल कल प्रबल दिशे दिशे कृतनारा
पावन संस्कृतधारा ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् ॐ शान्ति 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 सर्वेषां शुभं भवेत्। धन्यवादः। नमस्ते मम ध्वनि आगच्छति वा? आम् आयाति पूर्णरूपेण। आम संचालिका महोदयायाः कृते सूचनां ददामि यत् मया समाचारं विलिख्य अस्माकं परिक्षेत्र समन्वयक महोदयाय प्रेषितं, पुनश्च अस्माकम् ऑनलाइन संस्कृत शिक्षकाणां समूहः अस्ति तत्र प्रेषितम्। धन्यवादः। भ्राता एकम् इतोपि निवेदनं वर्तते यद् भवान् अद्य नाम यानि सूत्राणि बोधितवान् तानि कृपया यदि भवान् विलिख्य प्रेषयिष्यति तर्हि अस्माकं कृते किं किं भगिनि? यानि सूत्राणि अद्य भवान् बोधितवान् अस्मान्। अच्छा पञ्चककाराः खलु? जी। अस्तु अहं प्रेषयामि। धन्यवादः। अहं समन्वयक महोदयाय प्रेषयामि, ते भवतां कृते सर्वेषां कृते प्रेषयिष्यन्ति। जी भ्राता धन्यवादः। अस्तु धन्यवादः महोदय। अस्तु अधुना शिक्षक दिवसस्य आदृत्येयं गोष्ठी पूर्णताम् आगात्। भवतां सर्वेषां सहभागा स्नेहा आशीर्वादाः च एतं कार्यक्रमं यथासम्भवं कमलङ्करोत्। सर्वेभ्यः मम पुनः धन्यवादाः। जयतु संस्कृतं जयतु भारतम्। शुभरात्रिः। एकवारं पुनः सर्वेषां कृते शिक्षक दिवसस्य हार्दिक्याः शुभकामनाः। उत्तमाय सञ्चालनाय वर्धापनानि। शुभकामना। सर्वेभ्यः नमो नमः।